तटिल्लेखतन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णाम् अभ्युपरिकमलानां तव कलां महापद्माडव्या मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं। भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशजि निजसायुज्य पदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के हृतमभूत्। यदेतद्वद्रूपं सकलमरुणाभं त्रिनयनं कुशाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते दाता हरिरवति रुद्र क्षपयते। तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णादि च शिवः। तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोतं समकुटा।